नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भ्वादिपाठे सर्वेषां स्वागतम् अस्ति। अद्य 85-अधिक-100तमः पाठः प्रारभ्यते। विगते पाठे घ्रागन्धोपाधाने इति धातुं यावत् केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य धमा शब्दाग्निसंयोगयोः इत्यारभ्य धातुरूपाणि उच्यन्ते। धमा धातुः शब्दे अर्थे वर्तते, अग्निसंयोगे अर्थे च वर्तते। शङ्खः अस्माभिः धूमायते, शब्द्यते, शङ्खध्वनिः क्रियते। शङ्खध्वनौ अर्थे शब्दे अर्थे अयं धातुः वर्तते। अग्निप्रज्वालने अर्थेपि वर्तते। धमा धातोः स्थाने शप् प्रत्यय विषये षिद् विषये धमादेशो भवति। पा घ्रा धमा ते सर्वे धातवः अत्रैव सन्ति। पापाने ततः घ्रा गन्धोपाधाने पा घ्रा धमा ततः धमा। अग्रेष्ठा इत्यपि वर्तते। पा घ्रा धमा स्था। म्ना इत्यपि वर्तते। म्ना दाण क्रमशः एते सर्वे धातवः सन्ति। पाघ्राधमा इति सूत्रे उल्लिखिताः धातवः बहवः अत्र क्रमेण सन्ति। यथा पा स्थाने पिवादेशः, घ्रा स्थाने जग्रादेशः, तथैव धमा स्थाने धमः आदेशो भवति। लटि लोटि लङि विधिलिङि च चतुर्षु लकारेषु। अतः लटि रूपाणि भवन्ति धमति धमतः धमन्ति, धमसि धमथः धमथ, धमामि धमावः धमामः। लिटि तिपि णलि धातोः द्वित्वे लिटि धातोरनभ्यासस्य इति पूर्वस्य अभ्याससंज्ञायां हलादिशेषे मकारलोपे आकारस्य ह्रस्वः इति ह्रस्वे धकारस्य जस्त्वे कोश क्या कहते हैं अभ्यासे चर्चा इति जस्त्वेन दकारे दधमा आत औणलः इति नलः स्थाने औकारादेशे वृद्धौ रूपं भवति। एकवचने दधमौ, द्विवचने बहुवचने च आकारस्य लोपो भवति। आतो लोप इति च। अतः रूपाणि भवन्ति दधमौ, दधमतु, दधमु, दधमिथ, दधमाथ, दधमथुः, दधमा, दधमौ, दधमिव, दधमिम। गीतायां पांचजन्यं हृषीकेशो देवदत्तं धनंजयः पौंड्रं दधमौ महाशंखं भीमकर्मा वृकोदरः। दधमौ प्रयोगः प्रथम पुरुष एकवचने। लुटि धुमाता धुमातारौ धुमातारः, धुमातासि धुमातास्थः धुमातास्थ, धुमातास्मि धुमातास्वः धुमातास्मः। दृष्टि धुमास्यति धुमास्यतः धुमास्यन्ति, धुमास्यसि धुमास्यथः धुमास्यथ, धुमास्यामि धुमास्यावः धुमास्यामः। लोटि धमतु धमतात् धमतां धमन्तु, धम धमतात् धमतं धमता, धमानि धमाव धमामा। लङि अधमत् अधमताम् अधमन्, अधमः अधमतं अधमता, अधमं अधमाव अधमामा। त्वम् अधमः
अधम, हाँ, का अर्थ आ जाता है। त्वम अधमः अधमः, एकः अधमः सुबन्तः, एकः अधमः तिङन्तः। अधमस्त्वं यतो हि त्वम् अधमः। अग्रे विधिलिंगी धमेत धमेताम धमेयुः, धमेह धमेतम धमेता, धमेयम धमेव धमेम। आशीर्लिंगी ध्वा धातो हो संयोगादित्वात्, घूमस्थादि भिन्नत्वात्, घूमस्था गा पा जहा तिसा एतेषु नास्ति, अतः वान्यस्य संयोगादेः इति एत्वं विकल्पेन भवति। एत्व पक्षे धिमेयात् धिमेयास्ताम धिमेयासुः, धिमेयाः धिमेयास्तम धिमेयास्त, धिमेयासम धिमेयास्व धिमेयास्म। एत्वाभाव पक्षे धमायात् धमायास्ताम धमायासु, धमायाः धमायास्तम धमायास्त, धमायासम धमायास्व धमायास्म। अग्रे लुंगी लकारे, लुंगी लकारे सिचः लुक भवति, गात नहीं स्था धातु भविष्यति। धमा धमा धातु पाठस्तत्र नास्ति। गाति स्था भूपा भूभ्यः सिचः परस्मैपदेषु, स्था स्था धातु दृष्टि गता, तेन सह सूत्रः स्मृतः। अग्रे वर्तते स्थागति निवृत्तौ, तत्र दृष्टिः पतिता। इदानीं तो धुमा धातोः रूपाणि उच्यन्ते। धुमा धातोः लुङि सिचो लुगाभावे अध्मासीत् अध्माशिष्टाम् अध्माशिषुः, अध्मासीः अध्माशिष्टम् अध्माशिष्ट, अध्माशिषम् अध्माशिष्व अध्माशिष्म। अग्रे लृङि अध्मास्यत् अध्मास्यताम् अध्मास्यन् अध्मास्यः अध्मास्यतम् अध्मास्यत, अध्मास्यम् अध्मास्याव अध्मास्याम। अग्रे अस्तिष्ठा गति निवृत्तौ, गतेर विरामे चलन यह तिष्ठति, चलनात् विरमति, सा भवति स्थितिः। शोपदेशः धातुः वर्तते। धात्वादेः सहसः मूर्धन्यषकारस्य दन्त्यादेशे ष्टुत्व निवृत्तौ स्था इति धातुरूपं भवति। तस्य स्था स्थाने तिष्ठ आदेशो भवति। सित् प्रत्यय विषये पाघ्राध्मा स्था इब जिघ्र तिष्ठ। तर्हि लटि लोटि लङि विधिलिङि च तिष्ठ इत्यस्य रूपाणि। लटि तिष्ठति तिष्ठतः तिष्ठन्ति, तिष्ठसि तिष्ठतः तिष्ठथः तिष्ठथ, तिष्ठामि तिष्ठावः तिष्ठामः, तिष्ठ तिष्ठ। तिष्ठ इत्यस्यैव रूपाणि वदन्तु प्रथमं। यथा लटि तथा लोटि। तिष्ठतु तिष्ठतात् तिष्ठतां तिष्ठन्तु, तिष्ठ तिष्ठतात् तिष्ठतं तिष्ठत, तिष्ठानि तिष्ठाव तिष्ठाम। लङि अतिष्ठत् अतिष्ठताम् अतिष्ठन्, अतिष्ठः अतिष्ठतम् अतिष्ठत, अतिष्ठम् अतिष्ठाव अतिष्ठाम। विधिलिङि तिष्ठेत् तिष्ठेतां तिष्ठेयुः, तिष्ठेः तिष्ठेतं तिष्ठेत, तिष्ठेयं तिष्ठेव तिष्ठेम। सार्वधातुक लकारेषु रूपाणि उक्तानि। इदानीम् आर्धातुकेषु लिटि स्था धातोः रूपाणि तस्थौ तस्थतुः तस्थुः, तस्थिथ तस्थाथ
तस्थथुः तस्थ तस्थौ तस्थिव तस्थिम लुटी स्थाता स्थातारौ स्थातारः स्थातासि स्थातास्थ स्थातास्थ स्थातास्मि स्थातास्वः स्थातास्मः लिटि स्थास्यति स्थास्यतः स्थास्यन्ति स्थास्यसि स्थास्यथः स्थास्यथ स्थास्यामि स्थास्यावः स्थास्यामः यावत् स्थास्यन्ति गिरया यावद् विंध्य हिमाचलो यावद् गंगा च गोदा च तावत् रामायणी कथा रामायण कथा तावत् पर्यन्तं लोकेषु प्रचरिष्यति यावत् सूर्य चंद्रमसौ तिष्ठतः तस्मिन् लकारे रूपाणि उक्तानि लिटि अग्रे लङि विधिलिङि उक्तानि एव आशीर्लिङि आशीर्लिङि एत्वं भवति केन भवति तत्र घुमास्था इत्यत्र न पाठो वर्तते घुमास्था गा पा जहाति साम हलि तत्र वर्तते पाठः एत्वं नित्यं भविष्यति कथं न भविष्यति घुमास्था गापा जहाति साम इति पदस्य एर्लिङि इति सूत्रे अनुवृत्तिरस्ति अतः एर्लिङि इति सूत्रेण भूसंज्ञकानां षणनां धातूनां मा स्था गा पा जहाति हा सा एतेषां नित्यम् एत्वं भवति तत्र स्था धातुः अयं नित्यम् एत्वम् अर्हति वान्यस्य संयोगादेः इत्यनेन तु घुमास्थादि भिन्नस्य संयोगादेः विकल्पेन भवति अयं घुमास्थादि भिन्नो नास्ति घुमास्थादिषु एव वर्तते अतः अस्य संयोगादित्वेपि नित्यम् एव एत्वं भवति तेन आशीर्लिङ्गे रूपाणि भवन्ति स्थेयात् स्थेयास्तां स्थेयासु स्थेयाः स्थेयास्तं स्थेयास्त स्थेयासं स्थेयास्व स्थेयास्म अत्र ग्रन्थे स्थेयात् इति रूपं लिखितम् अपि वर्तते तथैव लुङि सिचो नित्यं लुक् भवति गाति स्था गुपा भुभ्यः सिचा परस्मैपदेषु स्था धातोः परस्य सिचः लुक् भवति सिज लुकि लुङि रूपाणि भवन्ति अस्थात् अस्थाताम् अस्थुः अस्थाः अस्थातम् अस्थात अस्थाम् अस्थाव अस्थाम लिङि अस्थास्यत् अस्थास्यताम् अस्थास्यन् अस्थास्यः अस्थास्यतम् अस्थास्यत अस्थास्यम् अस्थास्याव अस्थास्याम उपसर्गात् सुनोति इति सूत्रे अयमस्ति उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्था सेन यसेदसिच् संज्ञस्वञ्जां तेन उपसर्गस्थात् निमित्तात् इणः परस्य स्था धातोः सकारस्य मूर्धन्यादेशो भवति मूर्धन्यादेशे कृते ष्टुत्वेन थकारस्य ठकारो भवति यथा उपदेशे वर्तते तथा रूपं जायते तिष्ठति इति उक्त्वा अग्रे स्मारितं ग्रन्थकारेण षत्वं स्थादिष्वभ्यासेन इति षत्वम् अधितष्ठौ लिटि लकारे प्रथम पुरुषैक वचने किं रूपं भवति तस्थौ तत्र अधि इति उपसर्ग योगे अधि तस्थौ अत्र अधि इत्यत्र वर्तते षत्वस्य निमित्तम् इकारः
तस्मात् परः सकारो नास्ति। मध्ये त इति तकाराकार व्यवधानं वर्तते। तद् व्यवधाने कथं भवेत् षत्वं, तदर्थं सूत्रितं स्थादिष्वभ्यासेन चाभ्यासस्य। स्थादिषु प्राक्षितात्, प्राक्षितादड् व्यवायेपि इति सूत्रात् प्राक्षितात् इति अनुवृत्तं। सितात् प्राक् स्थादिषु धातुषु अभ्यासेन व्यवाये अपि षत्वं भवति। येषाम् एव च अभ्यासस्य भवति, न तु सुनोत्यादीनाम्। तत्र अभ्यासस्य त शब्दस्य व्यवधाने अपि उपसर्गस्थात् निमित्तात् इणरूपात् इकारात् परस्य धातोः स्था धातोः सकारस्य मूर्धन्यादेशो भवति। सकारस्य मूर्धन्ये मूर्धन्य षकार योगे थकारस्य ष्टुत्वे ठकारे रूपं भवति अधितष्ठौ। अधितष्ठौ, अधितष्ठतु, अधितष्ठुः, अधितष्ठिथ, अधितष्ठाथ, अधितष्ठथु, अधितष्ठ, अधितष्ठौ, अधितष्ठिव, अधितष्ठिम। लुटि लकारे स्थाता इति रूपम् अस्ति। तत्रापि अधि इत्यादि उपसर्ग योगे यत्र निमित्तं वर्तते इण इकार रूपः अधि, नि, वि, परि, प्रति एतादृशु उपसर्गेषु अनु, एतादृशु उपसर्गेषु पूर्वं प्रयुक्तेषु किं भवति? ततः परस्य धातोः सकारस्य षत्वं भवति। तेन स्थाता इति लुटि अधि इति उपसर्ग योगे अधि स्थाता अत्र उपसर्गात् सुनोति इति सूत्रेण। अत्र तु मध्ये व्यवधानं नास्ति, अतः अत्र उपसर्गात् सुनोति सुभति स्यति स्तौति स्तोभति स्था सेनय सेधसि च संजस्वञ्जाम् इति सूत्रेण किं भवति? स्था धातोः सकारस्य मूर्धन्यादेशो भवति। तद् मूर्धन्य षकार योगे थकारस्य ष्टुत्वे ठकारो भवति। तेन रूपं भवति अधिष्ठाता, अधिष्ठातारौ, अधिष्ठातारः, अधिष्ठातासि, अधिष्ठातास्थः, अधिष्ठातास्थ, अधिष्ठातास्मि, अधिष्ठातास्वः, अधिष्ठातास्मः। एवमपि एवमेव लृटि लकारेपि अधिष्ठास्यति, अधिष्ठास्यतः, अधिष्ठास्यन्ति इत्यादीनि पाणि भवति। किंच लुङि लकारे लृङि लकारे अडागम व्यवधानेपि भवति। केन सूत्रेण भवति? अडागम व्यवधाने प्राक्षितादड् व्यवायेपि। सितात् प्राक् ये सुनोत्यादयः तेषाम् अडागम व्यवधानेपि षत्वं प्रवर्तते। अयं सितात् प्राक् वर्तते स्था, अतः अस्य लुङि लकारे अस्थात् इत्यत्र अधि इत्यादि उपसर्ग योगे अधि अस्थात् यानी अध्यस्थात् प्राक्षितादड् व्यवायेपि इति सूत्रेण अड् व्यवधानेपि षत्वं भवति, रूपं भवति अध्यष्ठात्। तथैव लृङि अध्यष्ठास्यात्। एवमेव यथा अधि इति उपसर्ग योगे तथैव परि इति उपसर्ग योगे, प्रति इति उपसर्ग योगे स्थानं भवति ल्युटि, प्रति इति उपसर्ग योगे प्रतिष्ठानम्, अधि इति उपसर्ग योगे अधिष्ठानम्, अनु इति उपसर्ग योगे अनुष्ठानम्।
अनुष्ठानानि क्रियन्ते भवद्भिः आगच्छति देव्याः अनुष्ठानं यत्र निमित्तं नास्ति षत्वस्य तत्र न भवति प्रस्थानम् अत्र प्र इति उपसर्गे षत्वनिमित्तं नास्ति इण नास्ति अतः तत्र न भवति प्रस्थानं संस्थानं न भवति निष्ठा अत्र भवति नीति उपसर्गात् परस्य आस्था इत्यत्र न भवति सर्वाणि रूपाणि अस्यैव स्था धातोः सन्ति आस्था निष्ठा संस्थानं प्रतिष्ठानं अनुष्ठानं अधिष्ठानं तदुक्तं स्थादिस्वाभ्यासेन इति सत्वम् अधितष्ठौ उपसर्गादिति सत्वम् उपसर्गाद् उपसर्गादिति अर्थात उपसर्गात् सुनोति इत्यादि सूत्रेण अधिष्ठाता इत्यत्र तत्सूत्रं नोक्तं येन अड्व्यवधाने भवति प्राक्षिताद् अड्व्यवायेपि तदपि स्मर्तव्यं स्थेयात् अत्र एर्लिङ्गि इति नित्यम् एत्वं तथैव अस्थात् इत्यपि स्मर्तव्यं तत्र नित्यं सिज्लुक् भवति एवं प्रकारेण स्था धातोः रूपाणि जातानि षत्वविधयश्च उक्ताः प्रयोगाः अपि उक्ताः स्था धातोः क्त्वा प्रत्यये स्थित्वा इति रूपं भवति यथा ल्युटि स्थानं तथैव क्त्वा प्रत्यये स्थित्वा तत्र उपसर्गयोगे समासे उत्थाय स्था धातोः क्त्वा प्रत्यये स्थित्वा तस्य उद इत्यनेन समासे नए पूर्वे क्त्व ल्यप इति क्त्व ल्यवादेशे उत्थाय इति रूपं भवति यथा स्थानम् इत्यनेन उद इति उपसर्गयोगे उत्थानं तथा स्थित्वा इत्यनेन उद इति उपसर्गयोगे उत्थाय उत्थाय इत्यत्र प्रति इति उपसर्गयोगे प्रत्युत्थाय अग्रे मना अभ्यासे अभ्यासे अर्थे वर्तते मना धातुः अस्य मना धातोः मन इति आदेशो भवति सार्वधातुकेषु लकारेषु तेन लटि मनति मनतः मनन्ति मनसि मनथः मनथ मनामि मनावः मनामः लोटि मनतु मनतात् मनतां मनन्तु मना मनतात् मनतं मना मनानि मनाव मनाम अरे मनः त्वं मन मनो मन मन मनो मनो मन मनः मन मनो मनः कस्यापि प्रातिपदिकस्य रूपाणि न सन्ति त्रिषु वचनेषु अपितु एक मन इति एकं पदं तिङन्तं अपरं मनः इति पदं सुबन्तं मनः शब्दस्य संबोधने हे मनः त्वं मन लोटयुक्तानि लङि अमनत अमनताम अमनन् अमनः अमनतम अमनता अमनम अमनाव अमनाम विधिलिंगी मनेत मनेताम मनेयुः मनेह मनेतम मनेता मनेयम मनेव मनेम लिटि ममनौ ममनतुः ममनुः ममनिथा ममनाथा ममनतुः ममन ममनौ ममनिव ममनिम
लुटी म्नाता म्नातारौ म्नातारः म्नातासि म्नातास्थः म्नातास्थ म्नातास्मि म्नातास्म म्नातास्मः लिटि म्नास्यति म्नास्यतः म्नास्यन्ति म्नास्यसि म्नास्यथः म्नास्यथ म्नास्यामि म्नास्यावः म्नास्यामः। अग्रे आशीर्लिंगी अस्य म्ना धातोः संयोगादित्वात् घूमा स्था गा पा जाति सा इत्यत्र अनंतर्भावात् तद्भिन्नत्वात् विकल्पेन वान्यस्य संयोगादेः इति भवति। एत्वम् एतुपक्षे मिनेयात् एत्वाभाव पक्षे मनायात्। लुङि यमरम नमाताम शक्च इति सगागमे सिचः इति अमनासीत अमनाशिष्टाम अमनाशिषु अमनासीः अमनाशिष्टम अमनाशिष्ट अमनाशिषम अमनाशिष्व अमनाशिष्म। लिंगि अमनास्यत अमनास्यताम अमनास्यन अमनास्यः अमनास्यतम अमनास्यत अमनास्यम अमनास्याव अमनास्याम। एकः धातुः आकारान्तः अवशिष्यते अस्यापि रूपाणि वक्तव्यानि। दान दाने दाने अर्थे दान धातुः वर्तते घुसंज्ञकः अस्ति दाधाघ्वदाप् घुत्वात् एर्लिंगि इत्यनेन नित्यं एत्वं भवति अगातिस्था घुपा भुव्या इति नित्यं सिज्लुक् भवति। अन्यानि कार्याणि समानानि एव। सार्वधातुकेषु लकारेषु दाण इत्यस्य स्थाने यच्छ आदेशो भवति। लटि यच्छतः यच्छति यच्छतः यच्छन्ति यच्छसि यच्छतः यच्छतः यच्छामि यच्छावः यच्छामः। लिटि ददौ ददतुः ददुः ददिथ ददाथ ददथुः दद ददौ ददिव ददिम। लुटि दाता दातारौ दातारः दातासि दातास्थः दातास्थ दातास्मि दातास्व दातास्मः। लिटि दास्यति दास्यतः दास्यन्ति दास्यसि दास्यतः दास्यथः दास्यामि दास्यावः दास्यामः। लोटि यच्छतु यच्छतात् यच्छताम यच्छन्तु यच्छ यच्छतात् यच्छतम यच्छत यच्छानि यच्छाव यच्छाम। लङि अयच्छत अयच्छताम अयच्छन् अयच्छः अयच्छतम अयच्छत अयच्छम अयच्छाव अयच्छाम। विधिलिंगि यच्छेत यच्छेताम यच्छेयुः यच्छेह यच्छेतम यच्छेत यच्छेयम यच्छेव यच्छेम। आशीर्लिंगि एत्वे देयात् देयास्ताम देयासु देयाः देयास्तम देयास्त देयासम देयास्म देयास्म। लुङि सिज लुकि अदात अदाताम अदुः अदाह अदातम अदात अदाम अदाव अदाम। लिंगि अदास्यत अदास्यताम अदास्यन अदास्यः अदास्यतम अदास्यत अदास्यम अदास्याव अदास्याम। एवं प्रकारेण आकारान्तानां धातूनां रूपाणि जातानि। अत्र भवतु पाठविरामः। ओम शान्ति शान्ति शान्तिः।